एतं वेदं पठितवन्तः? मन्ये न दृष्टवन्तः। भवान् दृष्टवान्? भवान् दृष्टवान्? अच्छा। का दृष्टवान् आसीत्? का दृष्टवान्? भवती एतं वेदं दृष्टवती आसीत् वा? एतद् वेदं दृष्टवन्तः वा? प्रणमामि प्रणमामि हाँ, महोदय। मंगलम। स्वस्ति स्वस्ति स्वस्ति। ध्वनि किञ्चित् कर्तनं भवति मध्ये मध्ये। ध्वनि कर्तन भवति? न महोदय, सम्यक् अस्ति। अत्र पश्यन्तु, छन्दो नमस्कारः द्विधा। महोदय। नमस्कारः। स्वस्ति स्वस्ति देव्यै। पश्यन्तु, पिङ्गल छन्दः शास्त्रे द्विविधा छन्दः। अत्र पश्यन्ति? छन्दो द्विधा। एतस्य अर्थः कः? छन्दसः द्वौ प्रकारौ स्तः। वैदिकछन्दः, लौकिकछन्दः। वैदिकछन्दः, लौकिकछन्दः। ततः परं वैदिकछन्दसां तु प्रकाराः भिन्नाः सन्ति। वैदिकछन्दसां वयं यदि प्रकारम् इच्छामः तर्हि तस्य किञ्चित् भिन्ना भेदा। अधुना वैदिकछन्दसाम् अध्ययनं किञ्चित् पश्चात् यदा बहु संकल्पः भविष्यति भवताम् अध्येतुं, तर्हि वयं चालयिष्यामः। इदानीं लौकिकछन्दसां किञ्चित् परिचयं प्राप्नुमः। अत्र लौकिकं छन्दः अपि त्रिप्रकारकम् अस्ति, त्रिधा। लौकिकं छन्दः अपि त्रिविधम् अस्ति। किं किं छन्दः वदन्तु? गणछन्दः, मात्राछन्दः, अक्षरछन्दः। हाँ, इदानीं गणछन्दसि कानि छन्दांसि अन्तर्भवन्ति? आर्यादीनि छन्दांसि। गणछन्दसु आर्यादीनि छन्दांसि। आर्याछन्दः भवन्तः जानन्ति, आर्यावृत्तं प्रायः भवति। आर्यावृत्तस्य तस्य नाम अस्ति गणछन्दः।
गणच्छन्दसु आर्यादीनि वृत्तानि समाविष्टानि भवन्ति। मात्रा छन्दसु वैतालीयादीनि छन्दांसि अंतर्भवन्ति। अक्षर छन्दसु श्रियादीनि छन्दांसि अंतर्भवन्ति। तत्र कथयति एतेषां त्रयाणामपि अर्थात् गणच्छन्दसां, मात्राच्छन्दसाम्, अक्षरच्छन्दसाम् अथवा आर्यादीनां, वैतालीयादीनां, श्रियादीनां प्रत्येकं त्रिविधं भवति। कथं? समम्, अर्धसमं, विषमं च। समम् इत्युक्ते समपादम् अर्थात् यस्य चतुर्षु पादेषु समानानि अक्षराणि भवन्ति तत् समपादं छन्दः। यस्य अर्धसमम् इत्युक्ते अर्ध पादद्वयोः अथवा चतुर्षु पादेषु यदि अर्धं समम् अस्ति, अर्धं विषमम् अस्ति तर्हि अर्धसमपादम् इति उच्यते। विषमं च विषमपादम् अर्थात् एकपाद चतुर्णाम् अक्षराणां, द्वितीय अष्टानाम् अक्षराणां, तृतीय द्वादशानाम् अक्षराणां, चतुर्थ षोडशानाम् अक्षराणां तर्हि विषमपादम् इति उच्यते। अर्थात् अक्षर छन्दसां ज्ञाने पाद ज्ञानम् और समत्वं विषमत्वं सर्वम् अंतर्भवति। समपादाः, अर्धसमपादाः, विषमपादाः ज्ञातव्याः। तत्र समपादानां वयम् इदानीम् अध्ययनं कुर्मः। अर्धसमम् अथवा विषमपादानाम् इदानीम् अध्ययनं न आगतम्। समपादानाम् अध्ययनं कुर्मः। तत्र समपादमपि त्रिधा, समपादम् अपि द्विधा भवति, द्विप्रकारकं। तत् किं? साधारणं तो यत् किमपि भवन्तः दृष्टवन्तः तथा आरभ्य तनुमध्यातौ इत्यादीनि आरभ्य 26 अक्षराणि यावत् सर्वं साधारणम् अस्ति। तत्रैव तोटकं, तत्र भुजंग प्रयातं शार्दूलविक्रीडितम् अथवा शिखरिणी, मंदाक्रांता, वसंत तिलका इत्यादीनि सर्वाणि छन्दांसि साधारण मध्ये आगच्छन्ति। ततः परं दण्डकं भवति। दण्डक अर्थात् 26 उपरि दण्डक छन्द। दण्डक छन्दस्य छन्द दण्डकमपि त्रिविधं भवति। तत्र वृत्तगन्धी, चूर्णम्, उत्कलिका प्रायम् इति त्रिविधम् अस्ति। एवं छन्दसां विस्तरः अस्ति, प्रकारः अस्ति। एतस्य ज्ञानं किमर्थम् आवश्यकम्? संपूर्णं वेराइटी अथवा तस्य क्लासिफिकेशन इत्यादि न जानीमः चेत् छन्दसः पूर्णं ज्ञानं न भवति, तत्र सन्देहः आगच्छति। तो एतद्वयं वयम् इदानीं ज्ञातवन्तः। तो इदानीं वयं यत् अधीयानाः स्मः तत्र कस्य कस्य अस्ति अध्ययनं? सम अत्र गणच्छन्दांसि, मात्राच्छन्दांसि, अक्षरछन्दांसि भवन्ति। तेषु यत् समम् अस्ति, समपादम् अस्ति, तेषाम् इदानीं वयम् अध्ययनं कुर्मः। तत्र समपादम् अस्ति, तत्र अक्षराणां वदति। यथा उपेन्द्र वज्रा, इंद्र वज्रा, एतस्य तु प्रकारः उपजातिः अस्ति, किन्तु तद् अर्धसमपादं न भवितुमर्हति। सम्यक् ज्ञातव्यम्। एवमेव इदानीम् एतस्य वयं परिशीलनं कुर्मः। अत्र पश्यन्तु, मगणीयं पदं निर्मातुम् आवाहन् आसम्। तत्र भवन्तः क्लेशम् अनुभवन्ति इति भाति। मगणं शब्दं प्राप्तुम् इदानीं स्थानं न प्राप्नु। रामयोः
बालयोः कः गणः अभूत्? रगण। हाँ बालयोः पाठयोः रगण। छात्रयोः। हाँ, रगण। छात्रेषु पाठेषु। छात्रेषु पाठेषु सर्वं गुरु अस्ति मगण। मगण। नहीं, छात्रेषु छात्रेषु गुरु छात्रेषु रगण। पाठेषु रगण। रागेषु तगण भागेषु रगण। गुरु गुरु यागेषु। लघु। तगण तगण हैं? तगण। रगण। हाँ, बालानां छात्राणां योगानां रागाणां। मगण। मगन। मगण सर्वं गुरु। हाँ, तो तत्र तु अनुसन्धानं कर्तव्यम्। तेषाम् अनुक्षणं ज्ञानम् आवश्यकम्। एतत् अस्ति छन्दः समुद्रं, वाक् समुद्रः। पश्यन्तु, एषः अस्ति वाक् समुद्रः, शब्द सिन्धु महासमुद्रः। तत्र ये तरंगाः सन्ति एतानि एव छन्दांसि सन्ति। वाक् समुद्रे वाक् समुद्रस्य तरंगा ये सन्ति तानि एव छन्दांसि सन्ति नानाविधानि। वाङ् महासमुद्रे ये तरंगाः सन्ति एतानि एव छन्दांसि सन्ति। तर्हि अस्मिन् महासमुद्रे अवगाहनं करणीयम्। अद्य छन्दसां प्रकाराणां वयं ज्ञानं प्राप्तवन्तः। छन्दसां प्रकाराणां ज्ञानं प्राप्तवन्तः। तत्र इदानीं जिज्ञासां स्थापयन्तु, अग्रे इतोपि पठिष्यामः। महोदय, विगत दिवसे लिखितमस्ति तत्र किम् अस्ति तत्र गणानाम् उपरि विगतदिवसे लिखितवान् उक्ता उक्ता अत्युक्ता मध्या प्रतिष्ठा तेषां लेखन प्राप्स्यते वा? छन्दसः भेदः। अच्छा, लिखिताः सन्ति तैः? तदेव अहम् अत्र टङ्कणं करोमि। हाँ हाँ, अवश्यम्। किमासीत् तत्र? तत्र गणानां परिचय लिखितवान्।
औक्तपादः अत्युक्तपादः मध्यपादः तत्र पुनः संख्यानां कति संख्यकाः भवन्ति वयं विगतदिवसे आहत्य 1,07,00,000 एतानि सर्वाणि लिखितवान् तत्रैव अस्ति विश्वनाथ जडजङ्गमेन तत्र पीडीएफ वर्ड फाइल मध्ये अस्ति उन्मुक्त अस्ति तदेव अध अस्ति हाँ एकाक्षरं हाँ गायत्र पाद न विगतदिवसे लिखितवान् अहं तु त्रैष्ठवः पादः जगतः पादः तत्रैव अस्ति महोदय अहं तु तत्र प्रेषितवान् अत्र अस्ति तत्रैव प्रथमपृष्ठायाम् अच्छा अच्छा विश्वनाथ जडजङ्गमेन यत् फाइल् अस्ति तत्रैव अस्ति ओहो एतस्मिन् एव अहं तत् प्रेषितवान् न तत्र कलं कृत्वा हाँ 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 ओहो एवमस्ति अत्र हाँ तदेव हाँ तदेव अस्ति वा तत्र तत् भिन्नं भिन्नमस्ति अयं नास्ति एतदेव अधुना अवगतवान् कुत्र अस्ति अत्र पश्यामः भवती अच्छा किमपि छन्दोरचनां कृत्वा यदि आनीत तर्हि उच्यताम् आं महोदय जानामि खादामि पठामि नित्यं गायामि ध्यायामि नमामि नित्यं यत्रैव तत्रैव जपामि नित्यं सर्वस्य सम्प्राप्य जगाम नित्यम् तत् कुत्र गतम् एतद् डौन्लोड् मध्ये अस्ति
एतत् मया प्रेषिता तत्र डाउनलोड मध्ये भविष्यति। अच्छा अच्छा। डाउनलोड अधभागः अस्ति न तत्रैव। तदेव। न तदेव अपि नास्ति, अधभागे अस्ति एकम्, उपरि। एतदेव स्यात्। अयमेव। एतस्य किं प्रेषणीयमासीत्? उपरितः एकाक्षरतः। तत्र एकाक्षरतः बस अभवत्। अभवत्। कुत्र प्रेषणीयम्? समूहे मध्ये एव। अच्छा, समूहे। सर्वेषां कृते आगच्छति। अभवत्। अद्य शब्दानां निष्कासनाय अहम् एकं प्रकारं दर्शयामि। छन्दो विषये पश्यन्तु।
पठतु अर्चना जी, सुलोचना जी। जी महोदय। आं महोदय हम्म। पठामि। छंद विषये किंचित ज्ञानम्। आमां छन्दः। छंद छन्दो वेदस्य पञ्चमाङ्गमस्ति। वेदाः सन्ति छन्दोबद्धाः, अतः तेषामुच्चारणं निमित्ताय छन्दोज्ञानं नितरामुपेक्षितम्। छन्दोविधेनैतेनाङ्गेन छन्दसा सर्वेषामुच्चारणस्य विधिः तदगतिप्रकारः। तद् तद् तद्गणरीतिश्च विदिता। तद्गान रीतिश्च आम्, तद्गान रीतिश्च तद्गानरीतिश्च विदिता भवति। तस्माद्वैदिकमन्त्रोच्चारणप्रयोजनेन तदध्ययनं पूर्वमुचितम्। विना छन्दोज्ञानं यो याजनादिकार्याणि करोति, तस्य तानि सर्वाणि कार्याणि न भवन्ति फलदायकानि। स्पष्टतया कात्यायनेन उक्तम्। यो एतदपि पठनीयं महोदय? किमर्थं न पठिष्यति? प्रमाणमस्ति। आमाम्। यो ह वा अविदितार्षेय छन्दो दैवतब्राह्मणेन मन्त्रेण याजयति वा अध्यापयति वा स्थाणुं वर्क्षति, गत्ये वा पात्यते, प्रमीयते वा पापीयमान् भवति। पापीयान्। आमां पापीयान् भवति। छन्दशब्दः छन्द इति धातुना निष्पन्नः। छन्दसः आद्यः प्रवर्तकः आचार्यः पिङ्गलः। पद्यरचनायाः शास्त्रस्य छन्दः इति नाम। श्रुतिगतिनिरूपकस्य छन्दसो गमनानुकूलतदङ्गत्वमुच्यते। पाणिनीयशिक्षायां छन्दः पादौ तु वेदस्य इत्यनेन। विपुलफलकस्य वैदिकवाङ्मयस्य कृत्स्नार्थवगतिश्छन्दः अवलम्बते। लौकिकवाङ्मयस्य त्वर्थप्रतीतेः सुलभसाधनत्वेन अदमुपकरोति। साधनत्वेनेदम्। आम्, साधत्वेनेदम् उपकरोति। स्तुतिपूजाप्रसादजननाद्यनेकार्थं छन्दोऽनेकधा व्याख्यायत। छन्दांसि छान्दनात् इति निरुक्तोक्त्या। छादनात्। आम्, छादनात् इति निरुक्तोक्त्या वेदार्थवारकत्वेनेदं सम्प्राप्युज्यतेति। मृत्युभीतानां देवानां वेदं प्रविश्य छन्दोभिरावृत्तत्वमुच्यते। तदुक्तं छन्दोभिरच्छादयन्यदेभिश्छादयस्त्वछन्दसाम् छन्दस्त्वम् इति। वेदमन्त्राणां बाहुल्येन छन्दोपनिबध्यत्वात् कालान्तरे वेदापरपर्यायत्वेन छन्दश्शब्दः प्रयुक्तः। अतो क्षणम्। आं महोदय। एकक्षणम्। इदानीं पठतु किञ्चित् एतदहम् अन्तः। पठ्यताम्। आम्, अतो वैदिकार्थे छान्दसप्रयोगः छन्दोभ्यः समाहृत्य समाम्नाताः इति निरुक्तवाक्यञ्च तदर्थं दृढयति।
श्रुतिषु छन्दसो महनीयता वृषं गीता असुरकृतेभ्यो विघ्नबाधाभ्यो रक्षकत्वात् अत्र रक्षकत्वात् तस्य तच्छक्तिशाली सैनिक इव मतम् उक्तं च लघु करना इदानीं सम्यक् उक्तं च दक्षिणतो सुरान् पठामि महोदय दक्षिणतो शूरान् रक्षांसि त्वष्ट्राण्यपहन्ति त्रिष्टुपद्विर्जवो त्रिष्टुपर्द्विर्वज्रो वैरविष्टुद् अन्तर्विषयाः गोप्यताम् शब्दार्थः इतिहासः छन्दोबद्धानि गद्यपद्यानि वैदिकछन्दांसि भेदाः संख्या गायत्री छन्दः छन्दसां वितरणं ऋग्वेदश्छन्दः छन्दसि विभागाः वर्णगुणफलनिर्णयः त्रिविधवृत्तानि यतिः लघुगुरुविकारः चिह्नविचारः गणपरिचयः लक्षणसमन्वयप्रकारः प्रसङ्गानुगुणं छन्दः छन्दांसि गुणस्वामिनः फलानि च सम्बन्धाः लेखाः उद्धरणम् शब्दार्थः सम्पादयतु छन्दः अस्तु महोदय छन्दः इत्यस्य पदस्य व्युत्पत्तिरियं छन्दयति प्रीणति इति छन्दो वा छन्दयति आह्लादयति इति छन्दः अथवा छद्यते अतिथि छद्यते अनेनेति छन्दः छद्यते अनेनेति छन्दः छन्दांसिच्छादनात् इत्येतत् यास्ककथनात् वेदार्थवाचकं छन्दः इत्येतत्पदं छद छादने धातोर्निष्पन्नम् वेदावरणकारित्वात् छन्द इत्यस्य पदस्य युक्ततां दुर्गाचार्यः आह यदेभिरात्मनामाच्छादयन् देवा मृत्योर्बिभ्यतः तत् छन्दसां छन्दस्त्वम् हाँ एक क्षणम हम यदेभी एभी माने छंदों इन छंदों से अपने आप को आच्छादित किए देवता लोग हम मृत्यु से डरते हुए देवताओं ने इनसे अपने आप को आच्छादित कर लिए ढक लिए ओढ़ लिए तत्छंदसाम इसीलिए उसको छंद कहते हैं क्योंकि उन्होंने इसको आच्छादित किया था माने एक छंद माने कंबल जाड़े के महीने में कंबल आच्छादनम अस्ति अतः कंबला अस्ति हाँ तो मृत्यो हो रक्षक कंबला अर्थात मृत्यु शीतात बिभ्यताम देवानाम छंदांसी कंबल रूपाणि अभवन इति अर्थ हाँ अच्छा वाक्यमिदं आम् कुत्र वाक्यमिदं छान्दोग्योपनिषत् उपरि छान्दोग्योपनिषद्यपि पाठभेदेन प्राप्यते छन्दांसि छादनात् अस्यैवार्थस्य सम्पुष्ट्यां दुर्गाचार्यस्य पूर्वोक्तवाक्यमस्ति इदानीं
पाठक परिवर्तनम् इदानीम् अन्य पाठक पठिष्यति। चल पठतो विश्वनाथ जी। विश्वनाथ जी। जी महोदय, पठामि। इतिहासः। इतिहासः संहिता ब्राह्मणेषु छन्दोनाम्न उमुपलभ्यत्वात् प्रतीयते यत् छन्दो अङ्गस्य अपि उत्पत्तिः वैदिकयुग एव संवृता। अस्य वेदाङ्गस्य प्रतिनिधि ग्रन्थः पिङ्गळाचार्यकृतं छन्दः सूत्रम् अस्ति। छन्दः सूत्रस्य रचयिता कदा बभूव? अस्य पर्याप्त परिचयस्य अभावो अस्ति। ग्रन्थोऽयम् अष्टाध्यायेषु विभक्तः सूत्ररूपे अस्ति। प्रारम्भात् चतुर्थाध्यायस्य सप्तमसूत्रपर्यन्तं वैदिकछन्दसां लक्षणं प्रदत्तमस्ति। तदनन्तरं लौकिकछन्दसां वर्णनम् अस्ति। अस्य ग्रन्थस्य हलायुधः मृतसञ्जीवनी तदेव पठामः एकवारं महोदय। हलायुधः यजुर्वेदस्य काण्वसंहितायाम् उपरि भाष्यम् अलिखत्। हलायुधः एतस्य भाष्यस्य नाम ब्राह्मणसर्वस्वम् इति। सायणस्य परवर्तिनः अनन्ताचार्य आनन्दबोधप्रभृतयः बहुशः विद्वांसः काण्वसंहितायाः उपरि भाष्यानि चक्रुः। किञ्च सायणात् पर्वतेषु प्रधानाचार्येषु हलायुध एव शुक्लयजुर्वेदस्य काण्वसंहिता उपरि स्वभाष्यमस्ति उत्तमम्। हलायुधकृता मृतसञ्जीवनी व्याख्या प्रसिद्धा अस्ति। प्रातिशाख्येषु विशेषतः ऋक्प्रातिशाख्यस्य 16 पटले 18 पटले च छन्दसां विस्तृतं विवेचनम् अस्ति। अस्तु, छन्दोबद्धानि पद्यानि लौकिककाव्येषु छन्दोबद्धानि गद्यपद्यानि। लौकिककाव्येषु छन्दसः पादबद्धतायाश्च सम्बन्धम् एतावत् घनिष्ठम् अस्ति यत् पादेषु एव छन्दसो योजना मन्यते। तथा गद्यं तु छन्दोहीनरचनारूपेण सर्वस्वीकृतः भवति। वैदिकछन्दसो विषयो धारणा इयम् अमान्या अस्ति। प्राचीनाचार्यपरम्परानुसारेण गद्यमपि छन्दोबद्ध रचना एव मन्यते। दुर्गाचार्येण निरुक्तस्य संवृत्य निरुक्तं षड्वेदाङ्गेषु अन्यतमं। निरुक्तं निघण्टो महत्त्वपूर्णा टीका अस्ति। निरुच्यते निशेषेण उपदिश्यते तदर्थ अवबोधनाय पदजातं यत्र तत् निरुक्तमिति कथ्यते। निरुक्तं यस्मिन् आधारे प्रवृत्तं भवति, अर्थात् प्रत्येकं संज्ञापदं धातुना व्युत्पन्नो अभवत् इत्याधारस्तु नितान्तं वैज्ञानिकम् अस्ति। अस्यैव सम्प्रति नामस्ति भाषाविज्ञानम्। अस्य उन्नतिः अस्तु। कस्यापि ब्राह्मणस्य वाक्यं समुद्धृतं यस्य आशयोऽस्ति छन्दो विना वाणी समुच्चरिता न भवति। यथा नाछन्दसि वागुच्चरति इति। भरतमुनिनापि छन्दोविरहितं शब्दं नैव स्वीकरोति। छन्दोहीनो न शब्दोऽस्ति न छन्दः शब्दवर्जितम्। नाट्यशास्त्र 14 अध्याय 45 कारिका। कात्यायन मुनेः नाम्ना प्रख्यातं ऋक् यजुष परिशिष्टं पूर्वोक्तं तथ्यं स्वीकरोति। यथा छन्दो भूतमिदं सर्वं वाङ्मयं स्याद्विजानतः नाछन्दसि न चापृष्टे शब्दश्चरति कश्चन। वेदस्य न कोऽपि एवंविधो मन्त्रो अस्ति यः छन्दसो माध्यमेन न निर्मितो अस्ति। फलतो यजुर्वेदस्य मन्त्रो अपि यो हि निश्चयेन गद्यात्मको अस्ति छन्दो विरहितो नास्ति। तेन हि प्राचीनाचार्य
प्रथमाक्षरादारभ्य 4,100 अक्षरपर्यन्तं छन्दसां विधानं स्वग्रन्थेषु कृतवन्तः। ऋग्वेदस्य सामवेदस्य च सर्वे मन्त्राः छन्दोबद्धाः सन्ति। हृदयस्थ कोमलभावानाम् अभिव्यक्त्याः नैसर्गिक माध्यम छन्द एव अस्ति। अन्तःस्थलस्य मर्मस्पर्शिनो भावस्य अभिव्यक्तिकरणाय कविगणाः छन्दसा कमनीयकलेवरम् एव अन्विष्यन्ति। मन्त्राणां प्रधानम् उद्देश्यं यज्ञेषु उपास्य देवतायाः प्रसादनकार्ये एव अस्ति। तथेदम् अपि निश्चयेन वक्तुं शक्यते यत् देवतायाः प्रसादनस्य प्रमुखसाधनं मन्त्राणां गायनमेव भवितुं शक्यते। मन्त्राणां छन्दोबद्धतया ज्ञानं विना वेदमन्त्राः साधु उच्चारयितुं न शक्यन्ते। अतः छन्दोऽपि वेदाङ्गत्वेन स्वीक्रियते। विरचिते ऋक्प्रातिशाख्ये चरमभागे छन्दसां पर्याप्तं विवेचनं विद्यते। अस्य छन्दशास्त्रस्य पिङ्गलछन्दः सूत्रनाम्ना ग्रन्थः प्रसिद्धः अस्ति। वैदिकछन्दांसि पृथक् पृथक् स्वरूपम् आगच्छति। वैदिकानि छन्दांसि अनेक भेदो उपभेदवन्ति सन्ति। आश्रय प्रधानेषु वैदिकेषु छन्दसु इमानि गण्यन्ते यथा गायत्री, उष्णीक, अनुष्टुप, प्रकृति, बृहति, पंक्ति, त्रिष्टुप, जगति, अतिजगति, सक्वरी, अतिसक्वरी, कृति, अतिकृति, विकृति, संस्कृति, अभिकृति, उत्कृतिश्च। वैदिक छन्दसां विशिष्टता इयं यत् तानि अक्षरगणनायां भवन्ति नियतानि। न तत्र अक्षराणां गुरुलघुक्रमस्य अस्मिन् नियमविशेषः उक्तं च कात्यायनेन यदक्षरपरिमाणं तच्छन्दः। किञ्च लौकिकसंस्कृतस्य छन्दसु वार्तेयं नास्ति। तत्र तु वृत्तस्य अक्षराणां गुरुता लघुता निश्चितैवास्ति। शताब्द अनन्तरं लौकिकछन्दसां विकासः पूर्वोक्तेभ्यो वैदिकछन्देभ्यो जातः। लौकिकछन्दसु 4 चरणाः भवन्ति किन्तु वैदिकछन्दसु नियमोऽयं न भवति। भारतीय आचार्याणां मतानुसारेण वैदिकछन्दसां लक्षणनिर्धारणे अस्य तथ्यस्य नाधिकं महत्त्वम् अस्ति यत् तस्मिन् को अक्षरो लघुर् वा को अक्षरं गुरु अस्ति। किञ्च आचार्य सौनिकस्मिन् विषये विचारः कृतः। तस्य महत्त्वपूर्णं कथनमस्ति प्रातिशाख्ये अष्टाक्षरस्य पादो गायत्रेः 12 पादो जागतेः उपोत्तमाक्षरो लघुर्भवति 10 पादै वैराजेः 11 च पादे त्रेष्टुभै उपोत्तमाक्षरो गुरु भवति। वार्णिकछन्दः वृत्तम् अपि अभिधीयते। शौनकस्य इदं कथनं ऋग्वेदीय छन्दसु सुसंगतं भवति। पाश्चात्य विद्वांसु अपि एवं विधानं तथ्यानाम् आविष्कारं स्वानुशीलनेन कृतवन्तः। प्रत्येकस्य वेदस्य छन्दसां वर्णनम् अनुक्रमणिषु अतीव सूक्ष्मतया कृतमस्ति। कात्यायनेन ऋग्वेदीयस्य प्रत्येकस्य मन्त्रस्य छन्दसो निर्देशः सर्वानुक्रमण्यां कृतो अस्ति। वैदिकछन्दसु अक्षराणां गौरवलाघवयोः विचारम् अकृत्वैव तेषां सख्यायाः एवं विचारः क्रियते।
यदा कदा अन्य पादाक्षराणां समसंख्यकत्वे सत्यपि एकस्मिन् पादे संख्या अल्पतरा भवति तथा कुत्रापि अधिकतरेति अनियता इत्यं यथेच्छितं न भवति अपितु नियमतम एवं भवति एक द्वयोः अक्षरयोः अधिकता वा न्यूनता छन्दसः परिवर्तनस्य कारणं भवितुं न शक्यते अनेनास्य स्वरूपस्य हानिर्न भवति यदि कस्यापि छन्दसः एकाक्षर ऊनो भवति तदा तं निश्रित इति कथ्यते यदि स एव एकाक्षर अधिको भवति तदा भूरिक् इति विधीयते नियमतः त्रिपदा अष्टाक्षरा गायत्र्या अक्षराणां संख्या भवति 24 भवति किंच 23 अक्षराणां गायत्री निश्चित गायत्री तथा 25 अक्षराणां भूरिक् गायत्री कथ्यते अनेन प्रकारेण यत्र द्वौ अक्षरौ यत्र हीनौ भवतः तत्र विराट् भवति तथा यत्र द्वौ अक्षरौ अधिकौ स्तः तत्र स्वराट् भवति विराट् गायत्री तत्र 24 अक्षरा भवन्ति 22 अक्षराणामेव भूरिक् गायत्री तथा 26 अक्षराणां भवति यथा उनाधिकेनैकेन निश्चित भूरिजौ द्वाभ्यां विराट् स्वराजौ एकद्युनाधिका सैव निश्चित उनाधिका भूरिक् यदा कदा दिग्गोचरो भवति यत् कस्यापि एकेवाक्षरस्य अभावे छन्दः खञ्जः प्रतीतो भवति एतादृश्याम् अवस्थायां छन्दः नियमबद्धं कर्तुम् एकैवाक्षरम् अक्षरद्वयेन अवबोधनस्य अवस्था सर्वानुक्रमण्यां स्पष्टतः प्रदर्शिता अस्ति अस्याः प्रक्रियायाः पारिभाषिक शब्दः विहुनम् अस्ति अस्य सूत्रमस्ति यथा पादपूरणार्थं क्षेप संयोगाक्षरी भावद्विभेत् अर्थात् पादप्यर्थं क्षेप संयोगः तथा संधि जन्येकाक्षराणां पृथक्करणम् अवश्यमेव करणीयम् नियम 1 यत्र यण संधि द्वारेण यकारो वकारो वा भवति तत्र तं संयुक्ताक्षरं पृथक् कृत्वा मूलाक्षरयोः उच्चारणं कर्तव्यम् यथा त्रिपदा उष्णी छन्दसः उदाहरणे प्रतत मंत्रस्य द्वितीय चरणे पिबति सौम्यं मधु इत्यस्मिन् अष्टाक्षरेषु एकाक्षरस्य अभावो विद्यते अतः पादपूरणार्थं सौम्यम् इत्यस्य सौमि अ भवितव्यम् जगति छन्दसः अंतिम चरणे मूयत् दि उमत् तत्सवितुर्वरेण्यं वरेण्यम् इत्यत्र वरेणी अमिति द्वितीय वकारस्य पृथक्करणमु बृहत् संख्यकेषु मन्त्रेषु त्वमिति पदस्य उच्चारणं तु अं भवति क्वि गच्छ स्वः पते इत्यत्र स्वः सुः भवितव्यम् रेफस्य पृथक्करणम् अनेकेषु मन्त्रेषु इत्यस्य उच्चारणम् इंदिरा इति भवति यथा त्वं हव्यादिन्द्रः इत्यस्य उच्चारणं भवति तु अहं हव्यादिन्द्र इति चतुर्थ ए ओ इत्यतयोः गुणयोः एवं ऐ एवं औ इत्यनयोः
वृद्धि स्वस्य पृथक्करणं भवति। ज्येष्ठः तथा ज्येष्ठः, श्रेष्ठः श्रेष्ठः, प्रब्रह्मेत्विति ब्रह्म एतु इति भवति। पंचमः एकारस्य औकारस्य च अनन्तरं लुप्ताकारम् एङ्गः पदान्तादति इत्यनेन सूत्रेण पुनः स्थापनं कृत्वा उच्चारणं कर्तव्यम्। इन्द्रं वाजेषु नो अव, अत्र नो अव भवति। इन्द्रं सखायो नो संरमध्वम् अनु इत्येतस्य पदस्य पूर्वोच्चारणं भवितव्यम्। दीर्घ संधि जन्याकारं द्वावक्षर स्वरूपे एव परिवर्तनं कृत्वा उच्चारणीयं। यथा वदन् ब्रह्मा वदति वनीयान्, अत्र भवति ब्रह्म अवदति। आद्याद्यः श्वः श्वः, अत्र आद्याद्य अद्य अद्य, अत्र वात व अत। कात्यायनेन सर्वानुकमन्यां ऋग्वेदस्य सर्वेषां मंत्राणां छन्दसां निर्देशः कृतः। तदनुसारेण ऋग्वेदे छन्दसां संख्या गायत्री 67 एकचत्वारिंशदधिक-300, अनुष्टुप् छन्दसः 55-800, बृहति छन्दसः 81-100, पंक्ति छन्दसः 12-300, त्रिष्टुप् छन्दसः 53-240, जगति छन्दसः 58-1300, सर्वसंकुलेन 67-उत्तर-97 मंत्राः भवन्ति। प्रायः 30 मंत्राः अतिजगति चक्वरि अत्यष्टि प्रभृतिषु छन्दसु निबद्धाः सन्ति। एकपदा ऋचः 6, नित्यद्विपदा 17 च सन्ति। एवं ऋग्वेदे सर्वाधिकवारं छन्दः त्रिष्टुवम् एव अस्ति। ततः परं गायत्री छन्दोऽपि अस्ति। जगति अस्मादपि पश्चाद्वर्ती भवति। अतः त्रिष्टुप्, गायत्री, जगति एतान्येव त्रीणि लोकप्रियाणि छन्दांसि सन्ति। एक निमेषं पाठक परिवर्तनं किम् अस्ति? अर्चना अस्ति वा? हाँ अस्ति। न गतवती। हाँ ता भगिनी अस्ति, तस्य भगिनी। अर्चना अद्य पितृस्वसायाः गृहे गतवती, अतः अत्र नास्ति, ततः एव आगतवती। हाँ, भवती पठतु। आं महोदय, पठामि। भेदाः वेदे प्रयुक्तेषु छन्दसु लघुगुरुमात्रायाः अनुसरणं नैव क्रियते, केवलम् अक्षराणामेव गणना भवति। फलतः सर्वाण्येव वैदिकछन्दांसि अक्षरछन्दांसि एव सन्ति। अस्य द्वौ प्रमुखभेदौ स्तः। केवलमक्षरानुसारी छन्दः प्रकारेऽस्मिन् केवलम् अक्षरगणना भवति। एषु छन्दसु पादविभाजनस्य आवश्यकता न भवति। तानि च केवलानि अक्षरगणनानुसारिणी छन्दांसि मन्यन्ते। द्वितीयं पादाक्षरगणनानुसारी प्रकारेऽस्मिन् अक्षराणां पादेषु नियमिततया विभाजनस्य व्यवस्था वर्तते। अर्थादत्र पादे स्थितानामक्षराणां गणनायाम् उपरि
आग्रहो अस्ति आग्रहो अस्ति। आम्। संख्या वैदिकछन्दसां मुख्यभेदानां विषये मतैक्यं नास्ति, किञ्च समस्तानां वैदिकछन्दसां संख्या षड्विंशति षडस्ति न नवविंशति मन्यन्ते। नहीं, षड्विंशति। षड्विंशति मन्यन्ते। एतेषु प्रारम्भिकानि पञ्चछन्दांसि भेदे अप्रयुक्तानि सन्ति, तानि परित्यागावशिष्टानि छन्दांसि त्रिसप्तकेषु विभज्यन्ते। गायत्री छन्दः। गायत्री प्रथमं छन्दो अस्ति। अस्य प्रत्येकस्मिन् पादे षडक्षराणि भवन्ति, अतः प्रथमं सप्तकं गायत्र्याः छन्दसः प्रारभ्यते। अस्मात् पूर्ववर्तीनि पञ्चछन्दांसि गायत्री पूर्वपञ्चकम् इति नाम्ना ख्यातमस्ति। एतेषां नामानि निम्नप्रकारेण सन्ति। मा अक्षरसङ्ख्या 4, प्रमा अक्षरसङ्ख्या 8, प्रतिमा अक्षरसङ्ख्या 12, उपमा अक्षरसङ्ख्या 16, समा अक्षरसङ्ख्या 30 च। एतानि नामानि ऋक्प्रातिशाख्यानुसारेण एव सन्ति, किञ्च भरतस्य नाट्यशास्त्रे इमानि छन्दांसि क्रमशः उत अत्युक्त मध्यम प्रतिष्ठा सुप्रतिष्ठा इत्यादिभिः नामभिः विख्यातानि सन्ति। प्रथमसप्तकस्य सप्तछन्दांसि सर्वत्र तुल्यान्येव सन्ति। एतेषां नामानि सन्ति गायत्री 24 अक्षराणि, उष्णिक 28 अक्षराणि, अनुष्टुप 32 अक्षराणि, बृहति 36 अक्षराणि, पंक्ति 40 अक्षराणि, त्रिष्टुप 44 अक्षराणि, जगति 48 अक्षराणि च। द्वितीयसप्तकस्य सप्तछन्दसां नामानि अतिछन्दः इति नाम्ना ख्यातानि सन्ति। अस्य अक्षरसङ्ख्या पूर्वापेक्षया 4 अधिका वर्तते। यथा अतिजगति 52 अक्षराणि, शक्वरी 56 अक्षराणि, अतिशक्वरी 60 अक्षराणि, अष्टिः 64 अक्षराणि, अत्यष्टिः 68 अक्षराणि, धृतिः 72 अक्षराणि, अतिधृतिः 67 अक्षराणि। तृतीयसप्तकस्य छन्दसां नामानि कृतिः 80 अक्षराणि, प्रकृतिः 88 अक्षराणि, आकृतिः 88 अक्षराणि, विकृतिः 92 अक्षराणि, संस्कृतिः 96 अक्षराणि, अभिकृतिः 100 अक्षराणि, उत्कृतिः 100 अक्षराणि। सप्तकस्य विभिन्ननामानि सन्ति। भरतस्य नाट्यशास्त्रे एतेषां नामानि क्रमशः दिव्य, दिव्येतर, दिव्यमानुष्येत्यादीनि सन्ति। अभिनवगुप्ताचार्यस्तु अस्य नामकरणस्य सङ्केतं स्वकीये अभिनवभारती नाटके ग्रन्थे कृतवान्। प्रथमसप्तकस्य छन्दसां प्रयोगो
देवानां स्तुत्यवसरे क्रियते। अतो दिव्यनाम्नाख्यातिमिदमस्ति। मानवसम्बन्धीषु स्तुतिषु बहुशः प्रयुक्तत्वेन द्वितीयसप्तकं दिव्येतरत् अर्थात् मानवनाम्ना ख्यातिमस्ति। दिव्यः मनुष्यः च उभयप्रकाराभ्यां व्यक्तिभ्यां प्रयुक्तत्वेन तृतीयसप्तकं मानुषनाम्ना प्रख्यातमस्ति। लौकिकछन्दसां विकासः एभ्य एव वैदिकछन्दोभ्यः जातः। संस्कृतकवयः श्रुतिमाधुर्यं तथा सङ्गीतमस्य आरोहावरोहश्च ध्यात्वा एतेषु छन्दसु अक्षराणां गौरवं लाघवं च नियमेन आबद्धं कृतवन्तः। अन्येषां लौकिकाविष्कृतॄणां नामानि विलुप्तानि जातानि। किञ्च अनुष्टुप्छन्दसः आविष्कर्ता महर्षेर्वाल्मीकेः नाम प्रसिद्धम् अस्ति। वैदिकष्टुप्छन्दसः एव एकाक्षराणां छन्दसां विशेषतः इन्द्रवज्रोपेन्द्रवज्रयोः उभयः बभूव। जगति छन्दसो अक्षरछन्दांसां वंशस्थादीनां सामगानां च प्रियः शक्वरितो वसन्ततिलकायाः उत्पत्तिर्बभूव। अनेनैव प्रकारेण अन्येषां लौकिकछन्दसाम् उदयो ज्ञातव्यः। अधुना भवान् पठतु। छन्दसां विवरणम्। प्रथम सप्तकस्य निर्दिष्ट छन्दसां भेदः केवलम् अक्षरानुसारेषु छन्दसु उपलब्धो भवति। एतानि छन्दांसि अष्टप्रकारकाणि भवन्ति। दैव, आसुर, प्राजापत्य, आर्ष, याजुष, साम्न, आर्च, ब्राह्म प्रभृतीनि। एतेषु अपि अष्टसु छन्दसु द्वे चातुष्के स्तः। प्रथम चतुर्णां छन्दसां प्रथम चतुष्कम्, अन्तिम चतुर्णां छन्दसां द्वितीयं चतुष्कं च भवति। प्रथम चतुष्कस्य देव, आसुर, प्राजापत्यादीनां त्रयाणां छन्दसां यावन्ति अक्षराणि भवन्ति तावन्ति एव आर्षछन्दसुः भवन्ति। यत् अस्य चतुष्कस्य अन्तिमं छन्दः अस्ति। अनेनैव प्रकारेण द्वितीय चतुष्कस्य याजुष, साम्न, आचाराणां छन्दसाम् अक्षराणां सम्मिलिता संख्या अस्य चतुष्कस्य अन्तिम छन्दसि ब्राह्मे समुपलब्धा भवति। यथा गायत्र्या दैव, आसुर, प्राजापत्य भेदेषु क्रमशः 1, 15, 8 अक्षराणि भवन्ति। अस्य च सम्मिलिता संख्या 24 आर्ष गायत्र्यां भवति। अनेन रूपेण गायत्र्या याजुष साम्न आर्ष भेदेषु क्रमशः 6, 12, 18 अक्षराणि भवन्ति। यस्य सम्मिलिता संख्या 36 अक्षराणां ब्राह्मी गायत्र्याम् उपलब्धा भवति। एतेषु सर्वेषु आर्षप्रकारेषु एव वेदेषु सर्वप्रधानं तेषां बहुशः प्रयोगः भवति। उदाहरणानि यथा उष्णिक् 8 अक्षराणि विशिष्ट यजुर्वेदे, बृहति 36 शब्दाक्षराणि यजुर्वेदे, पंक्ति 40 अक्षराणि यजुर्वेदे, त्रिष्टुप्
चतुश्चत्वारिंशदक्षराणि यजुर्वेदे जगति अष्टचत्वारिंशदक्षराणि यजुर्वेदे ऋग्वेद छन्दः ऋक्षु प्रयुक्त छन्दसां गणना पादबद्धाक्षरैः भवति आर्ष छन्दसां भेदोपभेदस्य वर्णनं शास्त्रेषु कृतमस्ति प्रथमं गायत्री यस्मिन् छन्दसि पादत्रयं भवति किञ्च अस्मिन् एकपादात् आरभ्य पञ्चपादपर्यन्तं परिदृश्यते फलतः ऋग्वेदे एकपदा द्विपदा त्रिपदा चतुष्पदा पञ्चपदा इत्यादि स्वरूपेषु गायत्री छन्दः समुपलब्धमस्ति किञ्चात्र मुख्यतया त्रिपादा गायत्र्याः प्राचुर्यम् अस्ति अस्य छन्दसः निम्नलिखिताः भेदाः भवन्ति यथा प्रथमं त्रिषु पादेषु एकैकाक्षरस्य यदा न्यूनता भवति तदा तच्छन्दः पादनिश्चित गायत्री कथ्यते द्वितीयं यदा त्रयोऽपि पादा क्रमशः एकैकाक्षरेण वर्धते यथा प्रथमपादे षट् द्वितीयपादे सप्तम तृतीयपादे अष्टम वर्णाः भवन्ति आहत्य एकविंशति वर्णाः अक्षराः तदा सा गायत्री वर्धमाना कथ्यते तृतीयम् अस्य विपरीत पाद अक्षरा गायत्री प्रथम पादे अष्ट द्वितीय पादे सप्तम तृतीय पादे षट् आहत्य एकविंशति अक्षराणि भवन्ति प्रतिष्ठा नाम गायत्री प्रख्याता अस्ति चतुर्थं यदा पादेषु प्रथम पादे सप्तम अक्षरा द्वितीय पादे दश अक्षरा तृतीय पादे सप्त अक्षराणि भवन्ति तदा सा यवमध्या गायत्री कथ्यते पंचमं यवमध्यादो विपरीत पाद अक्षरा गायत्री नव प्रथम पादे द्वितीय पादे षडक्षराणि तृतीय पादे नवक्षराणि आहत्य चतुर्विंशति पिप्पिलिका मध्या नाम गायत्री प्रख्याता अस्ति उष्णिक अस्मिन् अष्टविंशति अक्षराणि पादत्रयं च भवति गायत्र्याः अस्मिन् चतुर्णाम् अक्षराणाम् आधिक्यं भवति अक्षरक्रमेण पादविचारो अस्यापि नाना भेदाः भवन्ति प्रथम पुरा उष्णिक प्रथम पादे द्वादशाक्षराणि अन्तिमे पादद्वये अष्ट अक्षराणि भवन्ति द्वितीय ककुपूष्णिक अस्मिन् छन्दसि मध्यमे पादे द्वादशाक्षराणि भवन्ति प्रथमे चान्त पादे अष्ट तृतीयं परोष्णिक अथवा उष्णिक अन्तिमे पादे द्वादशाक्षराणि भवन्ति प्रथमे द्वितीये च पादे अष्ट अक्षराणि भवन्ति पिपीलिका मध्या उष्णिक पादेषु क्रमशः एकादश द्वितीय पादे षट् तृतीय पादे एकादश आहत्य अष्टविंशति अक्षराणां सत्ता भवति अस्मिन् अनुष्टुप् छन्द अस्मिन् अक्षराणां संख्या 32 अस्ति अत्र प्रधानतः चत्वारः पादाः भवन्ति किञ्च त्रिपाद अनुष्टुप् छन्दसां संख्या पर्याप्ता अस्ति अस्य अनेके भेद प्रभेदा भवन्ति अनेक भवति यथा विराट अनुष्टुप् त्रिपादेषु अक्षर संख्या क्रमशः प्रथम पादे 10 द्वितीय पादे 10 तृतीय पादे 10 अक्षराणि भवन्ति द्वितीय विराट अनुष्टुप् पादत्रयेषु अक्षर संख्या प्रत्येकस्मिन् पादे एकादश एव भवन्ति तृतीय चतुष्पाद अनुष्टुप् अस्य छन्दसः प्रत्येक
अष्टावष्टाक्षराणि भवन्ति। ऐ, ऋग्वेदे च अस्य अनेक उदाहरणानि सन्ति। बृहति छन्द अस्मिन् छन्दसि अक्षराणां संख्या 36 तथा 4 पादाः भवन्ति। निम्ननिर्दिष्टाः सन्ति यथा प्रथम पुरस्तात् बृहति पादेषु अक्षराणां संख्या क्रमशः प्रथमपादे 12 द्वितीयपादे 8 तृतीयपादे 8 चतुर्थपादे 8 आहत 36 भवन्ति। द्वितीय उरो बृहति अथवा स्कन्धोग्रीवी स्कन्धोग्रीवी अपर नाम यमपुराणि द्वितीय 12 अवशिष्टे पादे 8 भवन्ति अर्थात प्रथम पादे 8 द्वितीय पादे 12 तृतीय पादे चतुर्थ पादे च 8 8 आहत्य 36। तृतीय भेद पथ्याबृहत्यां तृतीय पादे 12 अक्षराणि अन्त्ये पादे 8 अष्टाक्षराणि भवन्ति अर्थात प्रथम पादे 8 तृतीय पादे 8 द्वितीय पादे 8 तृतीय पादे 12 चतुर्थ पादे 8 आहत्य 37 वर्णा भवन्ति। चतुर्थ भेद उपरिष्टात् बृहति उपरिष्टात् अन्तिम पादे 12 अक्षराणि शेषे च अष्टावष्टाक्षराणि च भवन्ति। पंचम भेद शतो बृहति महाबृहति यत्र त्रयः पादा 12 अक्षराणि भवन्ति प्रत्येक पादे 12 अक्षराणि भवन्ति। एतत् सर्वानुक्रामण्याम् उभयबृहति नाम्ना अपि ख्यातम् अस्ति। पंक्ति बृहति छन्द अस्मिन् छन्दसि चतुर्णाम् अक्षराणां वर्धनात् एवास्य निर्माणं भवति अर्थात आहत्य 40 अक्षराणि भवन्ति। प्रायो अस्मिन् 4 पादाः भवन्ति। पंचपादाः पंचपङ्क्तिरति स्वल्पा अस्ति। अस्य निम्नलिखिताः प्रमुखाः भेदाः भवन्ति। प्रथम भेदः विराट् पंक्तिः 12 अक्षराणां 4 पादाः भवन्ति अस्मिन् अर्थात प्रत्येकस्मिन् पादे 10 अक्षराणि भवन्ति। द्वितीय भेदः शतो बृहति पंक्तिः अस्मिन् 4 पादाः भवन्ति। प्रतिपादम् अक्षराणां संख्या 12 प्रथम पादे द्वितीय पादे 8 तृतीय पादे 12 पुनः चतुर्थ पादे 8 आहत्य 40 संख्यका भवन्ति। विपरीताः पंक्तयः अस्मिन् पूर्वलक्षणस्य विपरीतलक्षणं भवति अर्थात प्रथम पादे 8 द्वितीय पादे 12 तृतीय पादे 8 पुनः प्रथम पादे 12 आहत्य 40। शतो बृहति पंक्ति अस्मिन् चतुर्थ भेद आस्तार पंक्ति यस्मिन् अत्र प्रथम पादे प्रथम द्वितीय पादौ च 8 एवं अंतिम 2 तृतीय तृतीय च 12 अक्षराणां सप्ता क्रमशः पादेषु भवन्ति। पंचमभेद यत्र पूर्वस्मात् लक्षणात् विपरीतं लक्षणं भवति अर्थात प्रथम पादे 12 द्वितीय पादे 10 एवं तृतीय अंतिमे च 8 8 अक्षराणां सप्ता भवति तत्र प्रस्तार पंक्ति छन्दो भवति। षष्ठभेदः संस्तार पंक्तिः अस्मिन् छन्दसि क्रमशः प्रथम पादे 12 द्वितीय तृतीय च 8 चतुर्थे 12 अक्षराणां पादा भवन्ति। पंक्ति प्रथम पादे 8 द्वितीय तृतीय च 12 अंतिमे च 8 अक्षराणां क्रमशः पादो भवन्ति। अंतिम
चतुर्थ्या पंक्ति यत्र अक्षराणां पंचपाद भवन्ति समस्तेन्द्र सूत्रम् अस्मिन्नेव छन्दसां निबद्धः अस्ति। षष्ठः छन्द प्रथम त्रिष्टु अस्मिन् एकादशाख्यानां अभिसारिणि यस्मिन् प्रथमादे 10 एवं तृतीयादे आख्याने भवन्ति। अस्य प्रथमपादे 12 तथा द्वितीये तृतीये चतुर्थे पंचमे पादे 8 अक्षराणि भवन्ति। एवं पंचपादेषु क्रमशः प्रथम द्वितीये 8 तृतीय पादे 12 एवं चतुर्थ पंचम पादे 8 अक्षराणि भवन्ति। जगति छन्द अस्मिन् छन्दे 8 अक्षराणि तथा 7 पादाः भवन्ति तथा प्रत्येकपादे 12 अक्षराणि भवन्ति। अस्य उपभेदः अपि उपलभ्यते। उपजगति अस्य प्रथमे पादद्वये 12 अक्षराणि भवन्ति, अन्तिमे पादद्वये 11 अक्षराणि भवन्ति। उपजगति अस्मिन् छन्दसि कश्चन 30 पादेषु 8 अक्षराणि भवन्ति। अवशिष्टयो द्वयोः पादयोः च 12 अक्षराणि भवन्ति। इदम् एव छन्दः पञ्चपादा जगति अत्यपि कथ्यते। द्वितीयभेदः महापङ्क्ति जगति अस्मिन् छन्दसि 8 अक्षराणां षड्पादा भवन्ति, अर्थात् द्वितीयस्य च सप्तकस्य छन्दः अतिछन्दः इति नाम्ना प्रख्यातमस्ति। आचार्य शौनकस्य वेङ्कटमाधवस्य च कथनानुसारेण द्वितीय सप्तकस्य छन्दांसि ऋग्वेदे समुपलब्धानि भवन्ति। तृतीय सप्तकस्य छन्दसामत्रं नितराम् अभावो अस्ति। अतः सप्तकस्य उल्लेखो न लभ्यते। ऋक्प्रतिशाख्ये आचार्य शौनकस्य स्पष्ट कथनमस्ति। सर्वादशत्रयी श्वेता उत्तरास्तु शुभेशजे वेङ्कटमाधवस्य अपि अस्य तथ्यस्य उल्लेखं कृतवान्। यथा चतुराधिकछन्दांसि दर्शितानि 14 यानि 10 अतीयस्वरा 10 उत्तराणि अर्थात् अति जगति 52 अक्षराणाम् अस्मिन् छन्दांसि पञ्चपादा भवन्ति। उदाहरणम् इन्द्र जोहवीमि मघवानमुप्रमम्। शतावरी 50 अक्षराणाम् अस्मिन् छन्दांसि सप्तपादा भवन्ति। उदाहरणम् प्रश्वेष्मीति। अतिशक्वरी 60 अक्षराणाम् अस्मिन् छन्दसि पञ्चपादा भवन्ति। उदाहरणम् प्रथम द्वितीये च 16 तृतीये पादे 12 एवं चतुर्थे अन्तिमे च 8। उदाहरणं सुषमा यात मद्रिभिः इति मन्त्रः। अष्टि छन्दः 64 अक्षराणाम् अस्मिन् छन्दसि पञ्चपादा भवन्ति।
प्रथमतः तृतीयपादपर्यन्तं 16 अक्षराणि तथा चतुर्थे पञ्चमे पादे च 8 अक्षराणि मन्त्रं त्रिकदुकेषु महिषो यवासीरम् इति मन्त्र। अत्यष्टि छन्द 68 अक्षराणाम् अस्मिन् छन्दसि सप्तपादा भवन्ति। अत्र प्रथम द्वितीय पादे 12 एवं तृतीये चतुर्थे पञ्चमे च 8 एवं चतुर्थ पादे 12 एवं षष्ठ पादे 8। द्वितीय छन्द 72 अक्षराणाम् अस्मिन् छन्दसि सप्तपादा भवन्ति। प्रथम द्वितीये 12 एवं तृतीय चतुर्थे पञ्चमे 8 षष्ठ पादे 16 पुनः सप्तम पादे 8 आहत्य द्विसप्तति अक्षराणि विद्यन्ते। अतिधृतिः 67 अक्षराणाम् अस्मिन् छन्दसः 8 पादाः भवन्ति। उदाहरणं स हि सर्गो न मारुतम् इति मन्त्रः। ऋक्प्रातिशाख्ये ऋग्वेदस्य सर्वाधिकायतस्य द्वयोः ऋचो निर्देशो अस्ति। यदि अविकर्षं भवति अर्थात व्यूहा भावे सति अवर्मः इन्द्र इति मन्त्रः ऋग्वेदे प्रथममण्डले 33+1 षष्ठमन्त्रे सर्वाधिकतया ऋचा भविष्यति। या भाष्यकारस्य उद्धतस्य मतानुसारेण 70 अक्षराणां छन्दो भविष्यति। विकर्षे सति स हि सर्गो न मारुतम् वेदे प्रथममण्डले 100 सूक्ते षष्ठ मन्त्रे सर्वाधिका यथा ऋक् भविष्यति। उद्भटानुसारेण 67 अक्षराणाम् अस्यां ऋचि 8 भवन्ति। छन्दसि विभागाः किं करिष्यामः? एतत् तु पठनीयमस्ति। भवती पठतु। भवती पठतु। आं महोदय पठामि। छन्दसि अधुना यद् विभागाः। दृष्टं, आमां। यद् वेदान् वयं दृष्टवन्तः तेषामेव एतत् कथनमस्ति। अतः तत्र तालिकायां दृष्टवती। इदानीं आमां। तस्य व्याख्यारूपं पठामः। छन्दसि विभागाः वैदिकलौकिकभेदेन। छन्दसां विभागाः एवं भवेत्। छन्दसि लिखितम्। अरे लिखितम् अस्ति, यद् लिखितं तदेव प्रमाणं न भवति। वयं यद् वदामः तत् अवगच्छतु। अस्तु महोदय। छन्दसां विभागाः। छन्दसां विभागाः वैदिकलौकिकभेदेन द्विविधस्य छन्दसो द्वितीये गणनामात्राक्षरभेदेन पुनस्त्रैविध्यम्। तत्र गणछन्दः आर्यादिः, मात्राछन्दः वैताल्यादिः, अक्षरच्छन्दः श्रेयादिः। त्रिष्वपि पुनस्त्रेधा समार्धसमविषमभेदेन विभागः। समदण्डकसाधारणाभ्यां द्वैविध्यम्। इत्थं भेदोपभेदेन विशिष्टानां छन्दसां गुरुलघुभावव्यवस्थया सह संख्यप्रकाराः सम्भवन्ति। तस्मादेतेष्वन्यतमस्या विनाभावत्ययैव वाङ्मयस्थितिः। वैदिकछन्दसां प्रयोजनमाह आचार्योऽवटः। स्वयं यशस्यमायुष्यं पुण्यं वृद्धिकरं शुभं कीर्तिमुग्
मुग्यं यशस्यश्च छन्दसां ज्ञानमुच्यते इति। जपयज्ञानुष्ठाने अस्य प्राशस्त्यब्रवीति कात्यायनः। यो ह वा अविदितार्षेयच्छन्दो दैवतब्राह्मणेन मन्त्रेण याजयति वाध्यापयति वा स्थाणुं वर्षति गर्तं वा पद्यति प्रवामीयते पापीयान् भवति। तस्मादेतानि मन्त्रे मन्त्रे विद्यात् इति देवतास्तुतौ वेदार्थनिर्णये ऋषिनिर्णये देवतानिर्णये यागनिर्णये च वैदिकछन्दसां नितरसाधारणप्रयोजनं वर्तते। वैदिकछन्दसामक्षरनियमो भवति। अत्राह कात्यायनः यदक्षरपरिमाणं तच्छन्दः इति पादनियमश्चात्र एकपादादृष्टपादान्तच्छन्दसां प्रवर्तते। लौकिकछन्दसां तु लघुगुरुगणनियमः चतुः पादनियमश्च द्वलक्षण्यं भजते। वेदे गायत्रीतः छन्दांसि समुपलभ्यन्ते तत्र चतुर्धा वर्गः क्रियते। प्राग्गायत्री छन्दः पञ्चकं मा प्रमा प्रतिमोपमा समासंज्ञकान्यत्र छन्दांसि भवन्ति क्रमेण। चत्वारि द्वितीये पादे 8 तृतीयपादे 12 चतुर्थपादे 16 पञ्चमपादे 20 अक्षराण्वितानि। विराङ्गदशायाम् अक्षरद्वयस्य न्यूनतायां क्रमेणैतानि हर्षिका विङ्गकामासंज्ञकानि भवन्ति। प्रथमसप्तकम् अत्र गायत्र्युविष्णुगनुष्टुप् बृहतिर्पङ्क्तित्रिष्टुप्छन्दांसि वर्तन्ते। एतेषां प्राजापत्यदैवासुरार्षयाजुष साम्नार्चब्रह्मसंज्ञका भेदाः भवन्ति। द्वितीयसप्तकम् इदमतिछन्द इत्युच्यते। अतिजगति शक्वरि अतिशक्वरि अष्टि अत्यष्टि धृति अतिधृति संज्ञकानि। तृतीयसप्तकम् कृति प्रकृति आकृति विकृति संस्कृति अभिकृति उत्कृति संज्ञकानि छन्दांसि अत्र वर्तन्ते। लौकिकछन्दसां विकासस्यैर्वैदिकछन्दोभिः अभवत्। कविभिः श्रुतिमाधुर्यं सङ्गीतस्यारोहावरोहक्रमश्च मनसि निधाय गौरवं लाघवच्चाक्षराणां विलोक्य छन्दांसि समुपभाव्यन्त। लौकिकछन्दसामुद्भवकेषु आनुष्टुभछन्दो निर्मातृकविवाल्मीकेरादिमत्वङ्गीक्रियते। अन्येषां छन्दसामुद्भावकाः तद्ग्रन्थानुपलब्धे न स्मर्यते इति केषाञ्चिदभिप्रायः। अनुष्टुप्वादिनां छन्दोभिः पुराणानि काव्यानि
स्तोत्राणि दर्शनग्रन्थाः प्रशास्तिः लौकिकविषयाञ्च यवरच्यन्त विरच्यन्ते च। लौकिकवाङ्मये अधिको भागः उपनिबध्यः। पद्यात्मकछन्दसः प्रचुरतया लम्बने उद्देश्यं चास्ति। ज्ञेयता गद्यान्मिश्रितपद्यशक्तिः हृदा हि वाद्यकलया कलितेव गीतिः इति वचनानुसारं ज्ञेयबन्धो बन्धान्तरमितिष्यते। राग संयोगो हि ज्ञेयतापादको भवति। अतः पद्यकाव्यनिर्माणप्रवृत्तिराधिक्येन सम्भवति। गद्ये अपि पद्यबन्धो अवलम्ब्यते कविभिः। रूपकेषु पद्यरचनाया इदमेव ज्ञेयत्वं कारणं। प्रयुक्तच्छन्दसोऽपि ज्ञेयताविरहे हतवृत्तत्वाख्यः काव्यदोषः परिगण्यते। यथा हन्त सततमेतस्याः हृदयं भिन्ने मनोभवः कुपितः इत्यत्र लक्षणानुश्रव्यरूपहतवृत्तत्वदोषमामनन्ति काव्यविदः। तस्माद्ज्ञेयता प्रयोजनकेऽपि छन्दसि ज्ञेयत्वमनिवार्यमित्याशयः। भावप्रकाशनं भावाभिव्यञ्जनफलकः शब्दप्रयोगः। भावस्तु अन्तस्यः स्वप्रकाशकापेक्षी। तत्प्रकाशिका वाक् संस्कारपूता स्यात्। संस्कृता सा भावस्य प्रकाशने समर्था भवति। तत्र छन्दाश्रीयते कविभिः। नाट्यशास्त्रे छन्दोविधान नामके चतुर्दशे अध्याये मुनिर्भरतः वाचीयत्नस्तु कर्तव्यो वाचीयत्नस्तु कर्तव्यो नाट्यस्येयं तनुः स्मृता। अङ्गनेपथ्यतत्त्वानि वाक्यार्थं व्यञ्जयन्ति। वाङ्मयानिह शास्त्राणि वाङ्निष्ठानि तथैव च। तस्माद्वाचः परं नास्ति वाग् हि सर्वस्य कारणम्। इत्यत्र छन्दसा वचःसंस्कारं समसूचयत्। अनुष्टुप्वदिच्छन्दसामवान्तरभेदेषु भावानुकूलतया तत्त्ववृत्तानि समाश्रयन्ते विपश्चितः। भक्त्यभिव्यञ्जने शिखरिणि अवलम्बन्ते शाङ्कर भगवत्पादाः शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् इत्यादिना सौन्दर्यलहरीं भक्तिपरवशतापादिनियमनेन वृत्तेन रचयामासुः। उपेन्द्रवज्रा इन्द्रवज्रा वसन्ततिलकादि वृत्तान्यप्याश्रयन्ते भावानुकूलानि। विप्रलम्भशृङ्गारे कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः इत्यादिना कविः कालिदासः मन्दाक्रान्ता वृत्तमालिङ्गतिः।
माधुर्यगुणेन मन्दं मन्दं हृदयं समाक्रान्तं न भवति न समाक्रान्तं न भवति न शार्दूलविक्रीडते वृत्ते तु कवयो रमन्ते सर्वविधभावानुकूलतया अस्यावलम्बनं सदृश्यते स्तोत्रकाव्यं प्रशस्तिप्रभृतयो रचनाविशेषा विरच्यन्तेऽस्मिन् वृत्ते भीरीशः मैसूरुः ओडेयर कृष्णराजस्य आस्थानस्थं कविरनञ्जुडः उपरि गतः आम् अवगत कविरनञ्जुडः छन्दो निरूपके यशोभूषणकाव्ये वृत्तरत्नावलीनामके शार्दूलविक्रीडितं वृत्तमुदाहरति अत्र तापमाश्रिजं सन्ततं गुणनिधे तापमाश्रिज सन्ततं गुणनिधे तापमाश्रिज सततं गुणनिधे माराधुना ते शरान् सूर्याश्वप्रतिमान वेगमहितान् सूर्याश्वप्रतिमान वेगमहितान् मर्मच्छिद्दः प्राणिनां क्लान्ताहनं विरहेण कृष्ण नृपस्ते सोढुं कथं शक्नुयाम् एणीश्रेणीतले सहेत किमहो शार्दूलविक्रीडितम् कृष्णराज भोपाल विरह तापम सहमाना नायिका मन्मथं प्रत्येवं वदति कविश्छन्दो मय्या वाण्या भूपतेः यशो वर्णयति अत्रैव त्यजामः श्वः पुनः पठामः सम्यक् अस्ति आं महोदय अस्तु तत्र लिङ्क् तत्र कृत्वा प्रेषयन्तु प्रेषयामि तदेव नास्ति महोदय तद् नास्ति महोदय तत्र अस्ति न वेल् मध्ये यत्र छन्द विकिपीडिया लिखितमस्ति कुत्र उपरि http एसे विकिपीडिया URL मध्ये अस्ति उपरि तदेव प्रेषयन्तु अस्तु पठामः एकवारं टङ्कणं लेखनमपि कर्तव्यं तत्र किमपि वाट्सप् मध्ये स्थापयन्तु आगमिष्यति तत् सेव् अपि करणीयम् ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतङ्गमय ॐ शान्ति शान्ति शान्तिः नमो नमः महोदय शुभरात्रि शुभरात्रि।